सुप्रभातं। मम नाम शशिकांत बांगरः। संगमनेर महाविद्यालयं संगमनेरम्। अद्याहं कालिदास दिनस्य विषये वक्तुमिच्छामि। महाकविः कालिदासः मम प्रियः कविः। सः कविकुलशिरोमणिः अस्ति। भारते महाकवीनां मध्ये कालिदासः प्रमुखः आसीत्। सः संस्कृतभाषायाः अमरकविः इत्यपि प्रसिद्धः। तस्य साहित्यम् उच्चकोटिभूतम् अस्ति। तेन रचितानि नाटकानि, काव्यानि, महाकाव्यानि च अस्मान् अद्यापि मोदन्ते। कालिदासस्य गौरवाय प्रतिवर्षं कालिदासदिनम् आचर्यते। कालिदासदिनं प्रतिवर्षम् आषाढमासस्य प्रथमे दिने, यदा आषाढस्य प्रथमवृष्टिः भवति, तस्मिन् दिने आयोज्यते। एषः दिवसः काव्यदिनम् इति अपि कथ्यते। कालिदासदिनस्य आयोजनम् अस्माकं संस्कृतभाषायाः संवर्धनाय, भारतीयसंस्कृतेः गौरवाय च आवश्यकं वर्तते। एतस्मिन् दिने सर्वत्र विद्यालयेषु, महाविद्यालयेषु, विश्वविद्यालयेषु च कविसम्मेलनानि, नाट्यप्रदर्शनानि, भाषणप्रतियोगिताः, संस्कृतपठनं, कालिदासकृतिस्मरणं च आयोज्यते। कालिदासदिनम् अस्माकं संगमनेर महाविद्यालये प्रतिवर्षं हर्षोल्लासेन आचर्यते। कालिदासः न केवलं भारते अपितु विश्वे प्रसिद्धः अस्ति। महाराष्ट्रे कालिदासस्य नाम्ना कविकुलगुरु कालिदास संस्कृतविद्यापीठमपि वर्तते। कालिदासः महाराज विक्रमादित्यस्य सभाकविः आसीत्। कालिदासस्य 7 कलाकृतयः आसन्। सः रघुवंशं, कुमारसम्भवं, मेघदूतं, ऋतुसंहारम्, अभिज्ञानशाकुन्तलं, विक्रमोर्वशीयं, मालविकाग्निमित्रम् इत्यादीनि अद्वितीयानि नाटकानि, काव्यानि, खण्डकाव्यानि च तेन रचयामास। तस्य रचनासु न केवलं सौन्दर्यम् अपितु जीवनदर्शनं, भावनारमणीयता च दृश्यते। कालिदासस्य काव्यं सौन्दर्यपूर्णं, भावपूर्णं, रसपूर्णं च अस्ति। विशेषतः मेघदूतम् इत्यस्मिन् काव्ये तेन विरह शृङ्गारस्य अद्भुतं चित्रणं कृतं। कालिदासस्य निसर्गवर्णनं रमणीयं विद्यते। तस्य शृङ्गारः तथा च उपमा अलङ्कारः प्रियः। तस्य जीवनस्य समाप्तिः कदा कुत्र च अभवत् इति स्पष्टं नास्ति। तथापि सः युगान्तरप्रभावं कुर्वन् अमरत्वं प्राप्तवान्। कालिदासस्य जीवनं यद्यपि पूर्णतया ज्ञातं नास्ति, तथापि तस्य काव्यरूपेण जीवितम् अमरं जातं। सः संस्कृतसाहित्ये सर्वोत्तमं स्थानं प्राप्तवान्। अद्यापि सः अस्माकं प्रेरणास्रोतः अस्ति। अतः कविषु कालिदासः मह्यम् अतीव रोचते। धन्यवादः।